अथ 14 सर्गः। निशाचरेन्द्रस्य निशम्यवाक्यम् सकुम्भकर्णस्य च गर्जितानि। विभीषणो राक्षसराजमुख्यमुवाच वाक्यम् हितमर्थयुक्तम्। वृतो हि बाह्वन्तरभोगराशिश्चिन्ताविशः सुस्मिततीक्ष्णदंष्ट्रः। पञ्चाङ्गुली पञ्चशिरोतिकायः सीतामहाहिस्तवकेन राजन्। यावन्नलङ्काम् समभिद्रवन्ति बलीमुखाः पर्वतकूटमात्राः। दंष्ट्रायुधाश्चैव नखायुधाश्च प्रदीयताम् दाशरथाय मैथिली। यावन्न गृह्णन्ति शिरांसि बाणारामेरिता राक्षसपुङ्गवानाम्। वज्रोपमा वायुसमानवेगाः प्रदीयताम् दाशरथाय मैथिली। न कुम्भकर्णेन्द्रजितौ च राजंस्तथा महापार्श्वमहोदरौ वा। निकुम्भकुम्भौ च तथातिकाय स्थातुम् समर्थायुधि राघवस्य। जीवंस्तु रामस्य न मोक्ष्यसे त्वम् गुप्तः सवित्राप्यथवा मरुद्भिः। न वासवस्याङ्कगतो न मृत्योर्नभो न पातालमनुप्रविष्टः। निशम्य वाक्यम् तु विभीषणस्य ततः प्रहस्तो वचनम् बभाषे। ननो भयम् विद्म न दैवतेभ्यो न दानवेभ्योऽप्यथवा कदाचित्। न यक्षगन्धर्वमहोरगेभ्यो भयम् न सङ्ख्येपत गोरगेभ्यः। कथम् नु रामाद्भविता भयम् नो नरेन्द्रपुत्रात् समरे कदाचित्। प्रहस्तवाक्यम् त्वहितम् निशम्य विभीषणो राजहितानुकाङ्क्षी। ततो महार्थम् वचनम् बभाषे धर्मार्थकामेषु निविष्टबुद्धिः। प्रहस्तराजा च महोदरश्च त्वम् कुम्भकर्णश्च यथार्थजातम्। ब्रवीत रामम् प्रति तन्न शक्यम् यथा गतिः स्वर्गमधर्मबुद्धेः। वधस्तु रामस्य मया त्वया च प्रहस्त सर्वैरपि राक्षसैर्वा। कथम् भवेदर्थविशारदस्य महार्णवम् तर्तुमिवाप्लवस्य। धर्मप्रधानस्य महारथस्य इक्ष्वाकुवंशप्रभवस्य राज्ञः। पुरोऽस्य देवाश्च तथाविधस्य कृत्येषु शक्तस्य भवन्ति मूढाः। तीक्ष्णा न तावत्तव कङ्कपत्रा दुरासदा राघव विप्रमुक्ताः। भित्त्वा शरीरम् प्रविशन्ति बाणाः प्रहस्ततेनैव विकत्थसे त्वम्। भित्त्वा न तावत् प्रविशन्ति कायम् प्राणान्तिकास्ते शनितुल्यवेगाः। शिताः शरा राघव विप्रमुक्ताः प्रहस्ततेनैव विकत्थसे त्वम्। न रावणो नातिबलस्त्रिशीर्षो न कुम्भकर्णस्य सुतो निकुम्भः। न चेन्द्रजिद्दाशरथिम् प्रवोढुम् त्वम् वारणे शक्रसमम् समर्थः। देवान्तको वापि नरान्तको वा तथातिकायोतिरथो महात्मा। अकम्पनश्चाद्रिसमानसारस्थातुम् न शक्ता युधि राघवस्य। अयम् च राजा व्यसनाभिभूतो मित्रैरमित्रप्रतिमैर्भवद्भिः। अन्वास्यते राक्षसनाशनार्थे तीक्ष्णः प्रकृत्या ह्यसमीक्षकारी। अनन्तभोगेन सहस्रमूर्धा नागेन भीमेन महाबलेन। बलात् परिक्षिप्तमिमम् भवन्तो राजानमुत्क्षिप्य विमोचयन्तु। यावद्धिकेशग्रहणात् सुहृद्भिः समेत्य सर्वैः परिपूर्णकामैः। निगृह्य राजा परिरक्षितव्यो भूतैर्यथा भीमबलैर्गृहीतः। सुवारिणा राघवसागरेण प्रच्छाद्यमानस्तरसा भवद्भिः। युक्तस्त्वयम् तारयितुम् समेत्य काकुत्स्थपातालमुखे पतन्सः। इदम् पुरस्यास्य स राक्षसस्य राज्ञश्च पथ्यम् स सुहृज्जनस्य। सम्यग्हि वाक्यम् स्वमतम् ब्रवीमि नरेन्द्रपुत्राय ददातु मैथिलीम्। परस्य वीर्यम् स्वबलम् च बुद्ध्वा स्थानम् क्षयम् चैव तथैव वृद्धिम्। तथा स्वपक्षेऽप्यनुमृश्य बुद्ध्या वदेत् क्षमम् स्वामिहितम् समन्त्री।
इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 14 सर्गः।